Ram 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 सर्वेभ्यः। Welcome to class 26 of Bhagavata Bhava. गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि, गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट्, तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा, धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। We shall continue with the chanting of shloka. We stopped at verse number 7. We'll continue with verse number 8. न विद्यते यस्य। न विद्यते यस्य, न विद्यते यस्य। यस्य च। यस्य च, यस्य च। जन्म कर्म वा। जन्म कर्म वा, जन्म कर्म वा। न नाम रूपे। न नाम रूपे, न नाम रूपे। गुणदोषः। गुणदोषः, गुणदोषः। एव वा। एव वा, एव वा। तथापि। तथापि, तथापि। लोकाप्यय। लोकाप्यय, लोकाप्यय। सम्भवाय यः। सम्भवाय यः, सम्भवाय यः। स्वमायया। स्वमायया, स्वमायया। तानि। तानि, तानि। अनुकालम्। अनुकालम्, अनुकालम्। ऋच्छति। ऋच्छति, ऋच्छति। न विद्यते यस्य च। न विद्यते यस्य च, न विद्यते यस्य च। जन्म कर्म वा। जन्म कर्म वा, जन्म कर्म वा। न नाम रूपे। न नाम रूपे, न नाम रूपे। गुणदोष एव वा। गुणदोष एव वा, गुणदोष एव वा। तथापि लोकाप्यय। तथापि लोकाप्यय, तथापि लोकाप्यय। सम्भवाय यः। सम्भवाय यः, सम्भवाय यः। स्वमायया तानि। स्वमायया तानि, स्वमायया तानि। तान्यनुकालमृच्छति। तान्यनुकालमृच्छति, तान्यनुकालमृच्छति। न विद्यते यस्य च जन्म कर्म वा। न विद्यते यस्य च जन्म कर्म वा, न विद्यते यस्य च जन्म कर्म वा। न नाम रूपे गुणदोष एव वा। न नाम रूपे गुणदोष एव वा, न नाम रूपे गुणदोष एव वा। तथापि लोकाप्ययसम्भवाय यः। तथापि लोकाप्ययसम्भवाय यः, तथापि लोकाप्ययसम्भवाय यः। स्वमायया तान्यनुकालमृच्छति। स्वमायया तान्यनुकालमृच्छति, स्वमायया तान्यनुकालमृच्छति। न विद्यते यस्य च जन्म कर्म वा, न नाम रूपे गुणदोष। दोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति। तस्मै नमः। तस्मै नमः। तस्मै नमः। परेशाय। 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 ब्रह्मणे। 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 अनन्तशक्तये। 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 अरूपाय। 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 उरुरूपाय। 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 नमः। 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 आश्चर्यकर्मणे। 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 तस्मै नमः परेशाय। तस्मै नमः परेशाय। तस्मै नमः परेशाय। ब्रह्मणेऽनन्तशक्तये। ब्रह्मणेनन्तशक्तये। ब्रह्मणेनन्तशक्तये। अरूपायोरुरूपाय। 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 नम आश्चर्यकर्मणे। नम आश्चर्यकर्मणे। नम आश्चर्यकर्मणे। तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये। तस्मै नमः परेशाय ब्रह्मणेनन्तशक्तये। तस्मै नमः परेशाय ब्रह्मणेनन्तशक्तये। अरूपायोरुरूपाय नम आश्चर्यकर्मणे। अरूपायोरुरूपाय नम आश्चर्यकर्मणे। अरूपायोरुरूपाय नम आश्चर्यकर्मणे। तस्मै नमः परेशाय ब्रह्मणेनन्तशक्तये। अरूपायोरुरूपाय नम आश्चर्यकर्मणे। कंटिन्यू। नमः। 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 आत्मप्रदीपाय। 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 साक्षिणे। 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 परमात्मने। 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 नमः। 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 गिरां विदूराय। गिरां विदुराय। गिरां विदुराय। मनसः। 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 चेतसामपि। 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 नम आत्मप्रदीपाय। नम आत्मप्रदीपाय। नम आत्मप्रदीपाय। साक्षिणे परमात्मने। साक्षिणे परमात्मने। साक्षिणे परमात्मने। नमो गिरां विदूराय। नमो गिरां विदुराय। नमो गिरां विदुराय। मनसश्चेतसामपि। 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 नम आत्मप्रदीपाय साक्षिणे परमात्मने। नम आत्मप्रदीपाय। साक्षिणे परमात्मने नम आत्मप्रदीपाय साक्षिणे परमात्मने। नमो गिरां विदूराय मनसश्चेतसामपि। नमो गिरां विदूराय मनसश्चेतसामपि। नमो गिरां विदूराय मनसश्चेतसामपि। नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि। सत्त्वेन। सत्त्वेन सत्त्वेन। प्रतिलभ्याय। प्रतिलभ्याय प्रतिलभ्याय। नैष्कर्म्येण। नैष्कर्म्येण नैष्कर्म्येण। विपश्चिता। विपश्चिता विपश्चिता। नमः। नमः नमः। कैवल्यनाथाय। कैवल्यनाथाय कैवल्यनाथाय। निर्वाण। निर्वाण निर्वाण। सुखसंविदे। सुखसंविदे सुखसंविदे। सत्त्वेन प्रतिलभ्याय। सत्त्वेन प्रतिलभ्याय सत्त्वेन प्रतिलभ्याय। नैष्कर्म्येण विपश्चिता। नैष्कर्म्येण विपश्चिता नैष्कर्म्येण विपश्चिता। नमः कैवल्यनाथाय। नमः कैवल्यनाथाय नमः कैवल्यनाथाय। निर्वाणसुखसंविदे। निर्वाणसुखसंविदे निर्वाणसुखसंविदे। सत्त्वेन। सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता। सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता। सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता। नमः कैवल्यनाथाय निर्वाणसुखसंविदे। नमः कैवल्यनाथाय निर्वाणसुखसंविदे। नमः कैवल्यनाथाय निर्वाणसुखसंविदे। सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता। नमः कैवल्यनाथाय निर्वाणसुखसंविदे। नमः शान्ताय। नमः शान्ताय नमः शान्ताय। घोराय। घोराय घोराय। मूढाय। मूढाय मूढाय। गुणधर्मिणे। गुणधर्मिणे गुणधर्मिणे। निर्विशेषाय। निर्विशेषाय निर्विशेषाय। साम्याय। साम्याय साम्याय। नमः। नमः नमः। ज्ञानघनाय च। ज्ञानघनाय च ज्ञानघनाय च। नमः शान्ताय घोराय। नमः शान्ताय घोराय नमः शान्ताय घोराय। मूढाय गुणधर्मिणे। मूढाय गुणधर्मिणे मूढाय गुणधर्मिणे। निर्विशेषाय साम्याय। निर्विशेषाय साम्याय। निर्विशेषाय साम्याय। नमो ज्ञानघनाय च। नमो ज्ञानघनाय च। नमो ज्ञानघनाय च। नमः शान्ताय घोराय मूढाय गुणधर्मिणे। नमः शान्ताय घोराय मूढाय गुणधर्मिणे। नमः शान्ताय घोराय मूढाय गुणधर्मिणे। निर्विशेषाय साम्याय नमो ज्ञानघनाय च। निर्विशेषाय साम्याय नमो ज्ञानघनाय च। निर्विशेषाय साम्याय नमो ज्ञानघनाय च। नमः शान्ताय घोराय मूढाय गुणधर्मिणे। निर्विशेषाय साम्याय नमो ज्ञानघनाय च। क्षेत्रज्ञाय। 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 नमस्तुभ्यं। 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 सर्वाध्यक्षाय। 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 साक्षिणे। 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 पुरुषाय। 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 आत्ममूलाय। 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 मूलप्रकृतये। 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 नमः। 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 क्षेत्रज्ञाय नमस्तुभ्यं। क्षेत्रज्ञाय नमस्तुभ्यं। क्षेत्रज्ञाय नमस्तुभ्यं। सर्वाध्यक्षाय साक्षिणे। सर्वाध्यक्षाय साक्षिणे। सर्वाध्यक्षाय साक्षिणे। पुरुषायात्ममूलाय। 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 मूलप्रकृतये नमः। मूलप्रकृतये नमः। मूलप्रकृतये नमः। क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे। क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे। क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे। पुरुषायात्ममूलाय मूलप्रकृतये नमः। पुरुषायात्ममूलाय मूलप्रकृतये नमः। पुरुषायात्ममूलाय मूलप्रकृतये नमः। Try reciting the whole thing. क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे। पुरुषायात्ममूलाय मूलप्रकृतये नमः। Very good. Next one. We'll tell. सर्वेन्द्रिय। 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 गुणद्रष्ट्रे। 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 सर्वप्रत्यय। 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 हेतवे। हेतवे हेतवे। असता। असता असता। छाययोक्ताय। छाययोक्ताय छाययोक्ताय। सदाभासाय। सदाभासाय सदाभासाय। ते नमः। ते नमः ते नमः। सर्वेन्द्रियगुणद्रष्ट्रे। सर्वेन्द्रियगुणद्रष्ट्रे सर्वेन्द्रियगुणद्रष्ट्रे। सर्वप्रत्ययहेतवे। सर्वप्रत्ययहेतवे सर्वप्रत्ययहेतवे। असताच्छाययोक्ताय। असताच्छाययोक्ताय असताच्छाययोक्ताय। सदाभासाय ते नमः। सदाभासाय ते नमः सदाभासाय ते नमः। सर्वेन्द्रियगुणद्रष्ट्रे सर्वप्रत्ययहेतवे। सर्वेन्द्रियगुणद्रष्ट्रे सर्वप्रत्ययहेतवे सर्वेन्द्रियगुणद्रष्ट्रे सर्वप्रत्ययहेतवे। असताच्छाययोक्ताय सदाभासाय ते नमः। असताच्छाययोक्ताय सदाभासाय ते नमः। असताच्छाययोक्ताय सदाभासाय ते नमः। Try reciting whole. सर्वेन्द्रियगुणद्रष्ट्रे सर्वप्रत्ययहेतवे असताच्छाययोक्ताय सदाभासाय ते नमः। Very good, very good. So today we will pause here. These are the recitation shlokas for today. I will recite the 7 verses we learned today from 8 onwards. Then we will move on to contemplation. न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणद्रष्ट्रे सर्वप्रत्ययहेतवे असताच्छाययोक्ताय सदाभासाय ते नमः।